वाचां मलं शरीरस्य च वैद्यकेन योपाकरोत्तं प्रवरं मुनीना पतञ्जलिं प्राञ्जलिरानतोऽस्मि। श्रूयते खलु? नमस्कारः आचार्ये, आं श्रूयते। दृश्यते खलु? श्रूयते आचार्ये, नमस्कारः आचार्ये। न दृश्यते वा? न दृश्यते। अधुना न। अधुना दृश्यते। दृश्यते खलु? अस्तु, तर्हि एतावत्पर्यन्तं कुत्र अस्माभिः स्थगितमासीत्? एकादेशे दीर्घग्रहणम् इति वार्तिकं प्रायः पठ्यमानमासीत् खलु? आम्। एकादेशे दीर्घग्रहणम् अर्थात् यत्र पूर्वपरयोः स्थाने एकादेशः विधीयते तत्र एकादेशे दीर्घग्रहणं कर्तव्यं भवति। आद्गुणः दीर्घः, वृद्धिरेचि दीर्घः इति तत्र उदाहरणानि अपि दृष्टानि। खट्वा इन्द्रः, खट्वेन्द्रः, पुनश्च खट्वा ओदनः, खट्वोदनः इत्यादिषु स्थानिनः त्रिमात्रचतुर्मात्रत्वात् आदेशस्यापि उभयोः स्थाने आदिश्यमानः यः सोऽपि त्रिमात्रिकः चतुर्मात्रिकः स्यात्। अतः तन्मा भूत् इति कृत्वा किं कर्तव्यं भवति? दीर्घग्रहणं कर्तव्यं भवति इति विचारः कृतः। इतः परम् अग्रे आक्षेपः क्रियते। किमिति? तर्हि दीर्घग्रहणं कर्तव्यं सूत्रेषु आद्गुणः पुनश्च वृद्धिरेचि इति यद् पूर्वपरयोः स्थाने एकादेशविधायकानि यानि सूत्राणि सन्ति तेषु सूत्रेषु तर्हि दीर्घग्रहणं कर्तव्यं भवति वा इति आक्षेपः। अर्थात् आद्गुणः दीर्घः, वृद्धिरेचि दीर्घः इति तत्र दीर्घः इति वक्तव्यं भवति वा इति पुनः आक्षेपः क्रियते। तत्तर्हि दीर्घग्रहणं कर्तव्यं, दीर्घग्रहणं तर्हि कर्तव्यं भवति खलु इति आक्षेपः। अतः तत्र समाधानमग्रे पठ्यते। न कर्तव्यं। हा, पङ्क्तिं पठन्ति वा? समाधानभाष्यं न कर्तव्यम्। उपरिष्टात् योगविभागः करिष्यते। अकस्वर्णे एको भवति, ततः दीर्घः दीर्घश्च स भवति। यः सः एकः पूर्वपरयोः इति एवं निर्दिष्टः इति। हा, तर्हि इदानीं किं समाधानं दीयते? तैः आक्षेपः कृतः सूत्रेषु तर्हि दीर्घः इति दलस्य ग्रहणं कर्तव्यम् इति आक्षेपे कृते समाधानम् उच्यते नास्ति। सूत्रेषु आद्गुणः दीर्घः इति ग्रहणं तत्र दीर्घग्रहणं कर्तव्यमिति नास्ति। तर्हि कथं सः अर्थः सिद्ध्यति इति चेत् तत्र अकस्सवणे दीर्घः इति सूत्रमस्ति। अकस्सवणे दीर्घः इति सूत्रे योगविभागः क्रियते। योगः इत्युक्ते सूत्रं, तस्य विभागः क्रियते इत्यर्थः। कथम् इति चेत् अकस्सवर्णे इति एकं सूत्रं क्रियते, द्वितीयं दीर्घः इति सूत्रं क्रियते। सम्यक् वा? तर्हि अकस्सवर्णे इति प्रथम योगः यः वर्तते तेन किमुच्यते इति चेत् तत्र अकः सवर्णे किं भवति? एकादेशः पूर्वपरयोः स्थाने एकादेशः भवति इति प्रथमयोगस्य अर्थः। अकः सवर्णे इति सूत्रस्य अकः सवर्णे अचिपरे पूर्वपरयोः स्थाने
एकादेशः भवति इति प्रथमयोगस्य अर्थः। अवगतं वा? किम् अकः सवर्णे अचिपरे पूर्वपरयोः एकादेशः भवति इति प्रथमः यः योगः वर्तते तस्य अर्थः। ततः किं क्रियते? दीर्घः इति द्वितीयं सूत्रं क्रियते। तस्य तर्हि कः अर्थः इति चेत् यः अकः सवर्णे अचिपरे पूर्वपरयोः स्थाने एकादेशः जायमानः सः एकादेशः दीर्घः आदिश्यते इति द्वितीयस्य अर्थः। दीर्घः इति सूत्रस्य अर्थः अवगतं? तर्हि दीर्घः इति ग्रहणं सूत्रे पुनः नापेक्षितम्। अनेनैव योगविभागेन तत्र दीर्घः इति योगविभागेनैव सः अर्थः साधयितुं शक्यते इति कृत्वा पुनः सूत्रे किं न कर्तव्यं? दीर्घ इति ग्रहणं न कर्तव्यम् इत्यर्थः। तदेव उच्यते तत्र न कर्तव्यम् उपरिष्टात् योगविभागः करिष्यते अकः सवर्णे एकः भवति अर्थात् अकः सवर्णे अचिपरे पूर्वपरयोः स्थाने एकादेशः भवति इत्यर्थः। ततः दीर्घः दीर्घश्च स भवति। कः? यः एकः आदिष्टः सः दीर्घः भवति इत्यर्थः। यः सः एकः पूर्वपरयोः इत्येवं निर्दिष्टः कः दीर्घः भवति इति चेत् पूर्वपरयोः स्थाने एकः यः निर्दिष्टः सः दीर्घः भवति इत्यर्थः। स्पष्टम्? आम्। अग्रे पठन्ति वा? दीर्घग्रहण आक्षेपभाष्यं तत् पठामि वा आचार्य? हा, सत्यं सत्यं। यः अपि तर्हि प्राप्नोति पशुं विद्धं पचन्ति इति। समाधानभाष्यं पठामि अग्रे आचार्य। एकवारम् आक्षेपं वदामि। इदानीं तर्हि किं तैः कृतम् इति चेत् योगविभागेन तत्र दीर्घः आदेशः भवति इति साध्यते इति उक्तं। यदि योगविभागेन तत्र इष्टसिद्धिः तर्हि अन्यत्र दोषः भवति इति दोषं दर्शयन्ति। अर्थात् यत्र दीर्घादेशः न इष्टः तत्रापि किं भवति? दीर्घादेशः प्राप्नोति इति दोषः इदानीं भवति इति आक्षेपं कुर्वन्ति। यः अपि तर्हि प्राप्नोति अर्थात् योगविभागेन यदि पूर्वपरयोः स्थाने एकादेशः दीर्घः विधीयते इति उच्यते तर्हि पशुं विद्धं पचन्ति इत्यादीनि रूपाणि सन्ति। तेषु दोषः इति आक्षेपः क्रियते। पशुम् इति रूपं कथं सिद्ध्यति इति ज्ञायते वा? एतत् द्विवचनम् अस्ति वा आचार्य? द्वितीयविभक्ति अस्ति वा? पशु इति प्रातिपदिकात् अम् प्रत्ययः। आम् प्रत्ययः आम्। ततः द्वितीय अमिपूर्वः इत्यनेन अमिपूर्व सूत्रेण इत्यनेन आम्। पूर्वपरयोः पूर्वपरयोः स्थाने स्थाने पररूप एकादेश। पूर्वरूपम् एकादेश पूर्वरूप एकादेश, क्षम्यतां, पूर्वरूप एकादेश। क्रियते तत्र। सत्यं वा? तर्हि आम्। पश्यन्तु पशुमित्यत्र पूर्वपरयोः स्थाने एकादेशः विधीयमानः। तर्हि अयम् इदानीं दीर्घः स्यात्। एकः पूर्वपरयोः इत्यधिकारे यः एकः आदेशः विधीयमानः सः तत्र दीर्घः इत्यनेन सूत्रेण दीर्घः क्रियते इति तैः समाधानं दत्तं पूर्वम्। सत्यं वा? तर्हि अत्र प्रकृतेऽपि इदानीं पशुमित्यत्रापि पशु अम् इति स्थिते पूर्वपरयोः स्थाने अमिपूर्वः इत्यनेन सूत्रेण पूर्वरूपम् एकादेशः विधीयते। तर्हि सः किं स्यात्? दीर्घः स्यात्। तदा पशूम् इति रूपं स्यात्। तत्तु न इष्टम् इति प्रथमः दोषः अवगतः वा? प्रथमः दोषः अवगतः वा? आम् आचार्य। द्वितीयम् अस्ति विद्धम् इति रूपं। कथं सिद्ध्यति विद्धम् इति? विद धातोः त प्रत्ययान्तरूपमस्ति। कः धातुः? विद। न विद धातोः नास्ति? न न विज धातोः? न न। विद्धम्। व्यधताडने इति एकः धातुः अस्ति। किं? व्यधताडने। ओ व्यध धातोः विद्धम्।
आं एवं सम्प्रसारणं जातमस्ति आचार्य तत्र एवं एवं गतम् व्यध अवगतम् एवं सत्यं व्यध इति धातोः क्त प्रत्ययः ततः ग्रहीज्या वै व्यधि इति एकं सूत्रमस्ति अस्तु वा तेन सूत्रेण किं भवति इत्युक्ते सम्प्रसारणं विधीयते ग्रहीज्या वै व्यधि इति तत्र व्यध इति धातोरपि ग्रहणं कृतमस्ति सूत्रे सम्यक् वा तर्हि तत् सूत्रे गृहीतानां धातूनां किं क्रियते सम्प्रसारणं क्रियते तर्हि प्रकृते व्यध इति धातोः सम्प्रसारणे कृते किं भवति सम्प्रसारणे कृते किं स्यात् व्यध इति वर्तते यकारस्य स्थाने इकारादेशः व्यध इत्यत्र ग्रहीज्या वै व्यधि इत्यनेन सूत्रेण सम्प्रसारणे कृते व्यध इत्यत्र विद्यमानः यः यकारः तस्य स्थाने इकारादेशः इज्ञणसम्प्रसारणम् इति उक्तमस्ति इति कृत्वा सम्यक् वा तर्हि किं जातं आम् वि अ अध त इति भवति वि अध त इति स्थिते सम्प्रसारणाच्च इति सूत्रमस्ति किं वदति तत् सम्प्रसारणाच्च इत्यनेन सूत्रेण यत्र सम्प्रसारणं जातं तत्र पूर्वपरयोः स्थाने पूर्वरूपम् एकादेशः विधीयते इति सम्प्रसारणाच्च इत्यनेन सूत्रेण उच्यते तर्हि किं भवति वि अध इत्यत्र इकार अकारयोः स्थाने पूर्वरूपे विधु इति भवति विधु त इति स्थिते जशस्तथोर्धोधः इत्यनेन सूत्रेण तकारस्थ तकारथकारयोः स्थाने धकारादेशः विधीयते तर्हि अत्र प्रकृते इदानीं क्त प्रत्ययस्थः यः तकारः तस्य स्थाने धकारादेशः ततः जलां जश् जषि इत्यनेन सूत्रेण जष्ट्वे कृते विध इति यः धातोः धकारः तस्य दकारे कृते विद्धम् इति रूपं सिद्ध्यति अवगतम् आम् आचार्य अवगतम् अत्र इदानीं पश्यन्तु सम्प्रसारणाच्च इत्यनेन सूत्रेण पूर्वपरयोः स्थाने एकः आदेशः कृतः तर्हि सः इदानीं तत्र सूत्रं प्रति दीर्घः इत्यनुवर्तते इति कृत्वा पूर्वपरयोः स्थाने आदिश्यमानः यः दीर्घः यः एकादेशः सः दीर्घः स्यात् तदा वीद्धम् इति रूपं स्यात् तत्तु न इष्टम् इति द्वितीयः दोषः अवगतम् आम् आचार्य इतोपि एकं दोषं दर्शयन्ति पचन्ति पचन्ति इति रूपं ज्ञायते आम् आचार्य डुपचष् पाके पचधातोः हा इति धातोः लटि बहुवचनं आम् प्रथमपुरुष बहुवचनं डुपचष् इति धातोः तिप्तर्झि इत्यनेन सूत्रेण झि प्रत्यये झेः स्थाने जोन्तः इत्यनेन सूत्रेण अन्तादेशे पच अन्ति इति स्थिते कर्तरि शप् इत्यनेन सूत्रेण शप् विकरणे पच अन्ति इति स्थिते अतो गुणे इत्यनेन सूत्रेण पूर्वपरयोः स्थाने एकादेशः विधीयते तदा पचन्ति इति रूपं सिद्ध्यति अयं यः अतो गुणे इत्यनेन सूत्रेण विधीयमानः एकादेशः सः दीर्घः स्यात् तदा किं स्यात् पचान्ति इति रूपं स्यात् तत्तु न इष्टम् इति तृतीयः दोषः नाम त्रिषु स्थानेषु दोषाः दर्शिताः अत्र इदानीं यदि एकः पूर्वपरयोः इत्यधिकारे पठितैः सूत्रैः तत्र अकस्वर्णे दीर्घः इत्यत्र योगविभागेन दीर्घादेशः साध्यते इति यदि उच्यते तर्हि यत्र दीर्घः न इष्टः तत्रापि दीर्घापत्तिः इति आक्षेपः क्रियते एतावत् स्पष्टम् इति भावयामि सत्यं खलु आम् आचार्य किन्तु अत्र आचार्य अतोगुणे इत्यनेन पूर्वपरयोः स्थाने पररूप गुणादेशः भवति इति भवतु अस्ति भवतु पूर्वरूपं वा तर्हि भवतु पररूपं वा भवतु आमाम् अस्तु अवगतं तर्हि आचार्य आम् तस्य सः दीर्घः भवति इति उच्यते एकादेशः यः जायमानः सः दीर्घः इत्यर्थः लब्धः पूर्वरूपं वा भवतु पररूपं वा भवतु तत्र क्लेशः नास्ति आम् आचार्य अग्रे हा अग्रिमं समाधानभाष्यं पठन्ति वा आम् आचार्य समाधानभाष्यं नैष दोषः
इह तावत् पशुमिति अमि एक इति इयता सिद्धम्। सः अयम् एव अयम् एवं सिद्धे सति यत् पूर्वग्रहणं तस्य एतत् प्रयोजनं यथा जातीयकः पूर्वस्तथा जातीयक उभयोः यथा स्यात् इति। अग्रे अपि विद्धमिति पूर्वः इति एव अनुवर्तते अथवा आचार्यप्रवृत्तिः ज्ञापयति न अनेन सम्प्रसारणदीर्घः भवति इति यत् अयं हलः उत्तरस्य सम्प्रसारणस्य दीर्घत्वं शास्ति। पचन्ति इति अतो गुणे पर इति इयता सिद्धम्। सः अयमेवं सिद्धे सति यद् किमस्ति यद् उपग्रहणं सम्यक् वाचार्य यद् रूपग्रहणं करोति तस्य एतत् प्रयोजनं यथा जातीयकं परस्य रूपं तथा जातीयकम् उभयोः यथा स्यात् इति। तर्हि समाधानं दीयमानं यद्यपि पूर्वपरयोः स्थाने आदिश्यमानः एकादेशः दीर्घः भवति इति उच्यते तथापि पशुं विद्धं पचन्ति इत्यत्र तु दोषः नास्ति इति उच्यते। कथं पशुम् इत्यत्र दोषः वार्यते इति प्रथमं तत्र वदन्ति ते। पशु अम् इति स्थिते अमिपूर्वः इत्यनेन सूत्रेण पूर्वरूप एकादेशे कृते पशुम् इति रूपं सिद्ध्यति। सत्यं खलु? अत्र पश्यन्तु, अमिपूर्वः इत्यत्र अमि इति सप्तमी विभक्तिः अस्ति। एकः पूर्वपरयोः इति सूत्रात् एकः इत्यनुवर्तते। अमि इति सप्तमी विभक्तिः अस्ति, तर्हि प्रथमयोः पूर्वसवर्णः इति सूत्रात् पूर्वसवर्णः इत्यनुवर्तते इति कृत्वा तत्र अमि पूर्वः इत्यत्र पुनः पूर्वम् इति रूपम् इति दलं न अपेक्षितम्। अमि इत्येव अलम्, यतः अमि इति सप्तमी इति कृत्वा सप्तम्याः परे इत्येतत् परे पूर्वत्र कार्यं भवति इत्यर्थः ज्ञायते। तर्हि अमि परे पूर्वसवर्णः एकादेशः दीर्घः आदिश्यते इत्यर्थः प्राप्यते। सत्यं वा? तर्हि सूत्रे पूर्वः इति दलं किं व्यर्थं सत् किं ज्ञापयति इति चेत् यथा जातीयकः पूर्वः वर्तते तथा जातीयकः एव एकादेशः भवति इति ज्ञापयति। तर्हि प्रकृते पशु अम् इत्यत्र पूर्वः यः उकारः सः ह्रस्वः वर्तते इति कृत्वा पूर्वपरयोः स्थाने आदिश्यमानः यः एकादेशः सः अपि ह्रस्वः एव भवति। तेन यः पशुम् इत्यत्र दीर्घादेशः प्राप्नोति इति दोषः उक्तः सः वारितः भवति। अवगतं वा? द्वितीयं विद्धम् इत्यत्र यः दोषः उक्तः आसीत् सः अपि वार्यते। कथम् इति चेत् वि अधु त इत्यवस्थायां सम्प्रसारणाच्च इति सूत्रेण किं कृतं? सम्प्रसारणात् अचिपरे पूर्वपरयोः स्थाने एकादेशः विहितः सम्प्रसारणाच्च इत्यनेन सूत्रेण। पश्यन्तु, अत्र यदि दीर्घः इति योगविभागः यदि स्यात्, नाम तस्य योगविभागस्य यदि अत्र अनुवृत्तिः, तर्हि खलु दोषः। दीर्घ इति यः योगः सः यदि अत्र अनुवर्तते सम्प्रसारणाच्च इति सूत्रे, तर्हि खलु पूर्वरूपं यदादिश्यमानं तद्दीर्घं स्यादिति वक्तव्यं। परन्तु अत्र किं नास्ति? दीर्घः इति योगस्य अनुवृत्तिरेव नास्ति। सम्यक् वा? सम्प्रसारणाच्च इति सूत्रं प्रति दीर्घः इति यः योगः सः अत्र नैव अनुवर्तते। तर्हि किं भवति? पूर्वरूपम् एकादेशः भवति इति केवलम् अर्थः प्राप्यते अधुना सम्प्रसारणाच्च इति सूत्रस्य। सम्यक्? तर्हि विद्धम् इत्यत्र किं? पूर्वरूपम् आदिश्यते इत्युक्तत्वात् इकारस्य एव आदेशः भवति, सः दीर्घः तु न आदिश्यते। किमर्थं? दीर्घ इति दलस्य अत्र अनुवृत्तिः नास्ति इति कृत्वा। स्पष्टम्? अथवा इतोपि एकं विद्धम् इत्यत्र समाधानं दीयते। किमिति चेत् तत्र हलः इति एकं सूत्रमस्ति। किं वदति? अङ्गावयवात् हलः परं यत् सम्प्रसारणं तदन्तस्य अङ्गस्य दीर्घः विधीयते हलः इत्यनेन सूत्रेण।
सम्प्रसारणं यत्र जातमस्ति तत्र सम्प्रसारणं यद् हलः परं यत् सम्प्रसारणं तदन्तस्य अङ्गस्य दीर्घः विधीयते इति उच्यते। तर्हि पश्यन्तु, यदि दीर्घः अपि सम्प्रसारणाच्च इत्यत्र दीर्घस्य अनुवृत्त्या एव यदि सः अर्थः साधयितुं शक्यते तर्हि पुनः हलः इति सूत्रं किमर्थम् अपेक्षितम्? दीर्घः यदि यदि यः दीर्घः इष्टः सः सम्प्रसारणाच्च इत्यत्र दीर्घ इति अनुवृत्त्या एव यदि साधयितुं शक्यते स्म तर्हि किमर्थं पुनः हलः इति सूत्रम् अपेक्षितम्? व्यर्थं खलु? अवगम्यमानं खलु? आम् आचार्य। व्यर्थं स्यात्, व्यर्थं सत्यं ज्ञापयति इति चेत् सम्प्रसारणाच्च इति सूत्रे दीर्घः इति अनुवृत्तिः नास्ति इति ज्ञापयति। तेन दीर्घादेशः न भवति इत्यतः पिद्धम् इति इष्टमेव रूपं सिद्ध्यति इति पिद्धम् इत्यत्र दोषः वार्यते। पश्यन्तु, अहमेकवारं पङ्क्तिं पठामि। नैष दोषः इह तावत् पशुमिति अमि एकः इति इयता सिद्धम्। अर्थात् अमि इति केवलं सूत्रं क्रियते चेत् एतावता एव इष्टार्थे सिद्धे सोऽयमेवं सिद्धे सति यत् पूर्वग्रहणं तस्येतत् प्रयोजनं यथा जातीयकः पूर्वः तथा जातीयकः उभयोः यथा स्यात्। इत्युक्ते यादृशः पूर्वः वर्तते तादृशः एव आदेशः भवति इति ज्ञाप्यते इत्यर्थः। विद्धमिति पूर्वः इत्येव अनुवर्तते, अर्थात् तत्र केवलं पूर्वः इत्यस्य तावदेव अनुवृत्तिः अस्ति, दीर्घः इत्यस्य अनुवृत्तिः नास्ति इत्यर्थः। अथवा आचार्य प्रवृत्तिर्ज्ञापयति, हलः इति यत् आचार्याणां प्रवृत्तिः अर्थात् आचार्याणां सूत्रं तद् ज्ञापयति यत् सम्प्रसारणाच्च इत्यत्र दीर्घः इत्यस्य अनुवृत्तिः नास्ति इति। अथवा आचार्य प्रवृत्तिर्ज्ञापयति न अनेन सम्प्रसारण दीर्घो भवति इति। यदयं हलः उत्तरस्य सम्प्रसारणस्य दीर्घत्वं शास्ति। स्पष्टमेतावत्? आम् आचार्य। इतोपि एकः तृतीयः दोषः उक्तः आसीत् पचन्ति इत्यत्र अतो गुणे इत्यनेन सूत्रेण किं दीर्घ एकादेशः स्यादिति, परन्तु पश्यन्तु अतो गुणे इत्यनेन पररूपम् एकादेशः कृतः तत्र। सत्यं वा? एङि पररूपम् इति सूत्रात् पररूपम् इति अनुवर्तते। तर्हि अपदान्ताद् अकारात् गुणे परतः पररूपम् एकादेशः भवति इत्यर्थः प्राप्यते अत्र इदानीं। सत्यं? तर्हि तत्र पश्यन्तु, पररूपम् इत्यत्र पररूपमिति ग्रहणं मास्तु। किं वदामः? केवलं परमित्येव तत्र किं एङि पररूपमिति सूत्रात् पररूपमित्यस्य अनुवृत्तिः स्वीकृता वर्तते अतो गुणे इति सूत्रं प्रति। परन्तु इदानीं किम् उच्यते इत्युक्ते केवलं परः इत्तावदेव परः इत्यस्य अनुवृत्तिं स्वीकुर्मः। किम्? अतो गुणे अर्थात् अपदान्ताद् अकारात् गुणे परतः परः एकादेशः भवति इति वदामः। सम्यक् वा? रूपमिति कुतः वक्तव्यम्? रूपग्रहणं न कर्तव्यं, तद्व्यर्थं स्यात्। व्यर्थं तत् किं ज्ञापयति इति चेत् परस्य यद्रूपं तादृशम् एव अत्र तादृशः एव आदेशः भवति इति ज्ञापयति। अवगतं वा? तदेव उच्यते पचन्ति इति अतो गुणे परः इति यथा सिद्धम् एतावदुक्ते सत्येव इष्टार्थे सिद्धे सोऽयमेवं सिद्धे सति यद्रूपग्रहणं करोति पररूपम् इति यद्रूपग्रहणं करोति तस्य एतत् प्रयोजनं यथा जातीयकं परस्य रूपं तथा जातीयकम् उभयोः यथा स्यात्। परस्य यद्रूपं तदेव उभयोः स्थाने आदिश्यमानस्यापि रूपं भवति इति ज्ञाप्यते। स्पष्टम्? आम् आचार्य। तर्हि अकस्रवणे दीर्घः इत्यत्र योगविभागादेव दीर्घः सिद्ध्यति इति कृत्वा पुनः एकादेशे दीर्घग्रहणं न अपेक्षितम् इति साधितम् इदानीम्। एतावत् भवतु, अग्रिमं श्वः अनुवर्तयामः। अत्र समापयामः वा अधुना? अवगतं खलु? आम् आचार्य, अवगतं, स्पष्टं। धन्यवादः। तर्हि समापयामः। योगेन चित्तस्य पदेन वाचां मलं शरीरस्य च वैद्यकेन योपाकरोत्तं प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि। धन्यवादाः। धन्यवादः आचार्य, नमस्कारः।